ओम श्री परमात्मने नमः। तृतीय अध्याय श्री अर्जुनवाच व्यायाम सिद्धिकर्मणमस्ते मतं रुधि जनार्दन तत्किं कर्माणि घोरे मां नियोजयसि केशव यामि श्रीभगवाक्येन रुद्धिर्मोहाय शिवमे तदेकं वद निश्चित्य जेदन श्रेयो हमात्मया। श्री भगवान वाचं लोकेस्मिन् विधानेष्टा पुरा प्रकृतं मया नघ ज्ञान योगेन संचन्नं कर्म योगेन योगिनां न कर्मणि कर्मणारम्भं नष्कर्म्यं पुरुषोऽश्नुते न च संन्यासनदेवं सिद्धिं समधि गच्छति नहि कश्चित् क्षणमपि जातुतिष्ठत्य कर्मकृत् कार्यते शमसकर्म सर्वप्रकृतिजगुणे त्वमिन्द्रियाणि संयम्य जवास्तेव न सस्वरम् इन्द्रियार्थविमूढात्मा मिथ्याचारं समुच्यते यस्मिन्द्रियाणि मनसा नियम्यारभते गुणं कर्मेन्द्रियं कर्मयोगमसक्तमस विशेष्यन्ते नियतं गुणकर्मं त्वं कर्मज्ञायं हि कर्मणः शरीरजात्रापि निसंगते न प्रसिद्ध्योदकर्मणः जज्ञार्थात् कर्मनेत्रं लोकयो कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तं संगसमाश्चरम् सहजज्ञं प्रजां सृष्ट्वां पुनर्वाचं प्रजापतिः अनेनं रसमनिगेशमध्वमे सर्वो मस्तेकं कामधु देवान् भावयतानेन जगदेवा भावयं त्वं परमेश्वर भावयन्त्यः श्रेयं परमाव्यासंस्थम् इष्टान् भोगान् हि निर्मोदेव दशन्ते यज्ञभाविताः तैवाताङ्गं प्रदायेभ्यो यं भवते निष्ठुनैव स यज्ञश्रेष्ठास्य न सन्तो मुच्यन्ते सर्वं किल्बिषि भुञ्जन्ते ते त्वघं पाप ये पचन्त्यात्मं कर्मः अम्लार्भवन्ति भूतानि पर्जन्यादन्न सम्भव यज्ञर्भवते पर्जन्ये यज्ञं कर्मं समोद्भव कर्मोद्ब्रह्मोद्भवमिति ब्रह्माक्षर समोद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यमजाज्ञे प्रतिष्ठितम् एवं ब्रह्मति तच्चक्र मनोबोधयति हाज अधायोरेन्द्रियं रामो भगवत सजीवति यस्वापरतिरेव स्यादात्मतृप्तं समानम् आत्मनेव सन्तुष्टस्य कार्यं न विद्यते नैवस्तस्य कृते लाभो ज्ञातो तेनेह कश्चन
न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रय तस्मात् सतत कार्यं कर्म समाचर आसक्तो ह्यचरन् कर्म परमाप्नोति पुरुष कर्मण्येव हि संसिद्धिर्स्थिता जनकादयः लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि जदजनाचरति तत्त्वदेवतरो जनः जगत्प्रमाणं कुरुते लोकस्मादनुवर्तते न मे प्रार्थनास्तिं कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यं भक्त एव कर्माणि यदि ह्यजनवतये जतो कर्मणि न तन्द्रितः मम भक्तानुवर्तन्ति मनुष्यां प्रार्थन सर्वस्य उच्छिदेयोर्मे लोका न पूज्यात्मचेदहं शङ्करस्य शङ्करपास्य नोपंहन्यामिमं प्रजा सगतां कर्मणि विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्यास्तथा सगता सिक्किमेषु लोकसंग्रह न बुद्धिरेण जनाये ज्ञानं कर्म संगीनं जोषये सर्वकर्माणि विद्वान् समासर प्रकृते क्रियमाणानि गुणी कर्माणि सर्वशः अहंकार विमूढात्मा तदाहमेति जनते तत्त्वविदुर्महाबाहो गुणकर्म विभागयोः गुणागुणसुगतं च इति मत्वा न सज्जते प्रकृते गुणसम्मूढ चलन्ते गुणकर्मसु तन्स्म विदुर्युन्नान् कृष्णेनं विचारय भये सर्वाणि कर्माणि संन्यास्याध्यात्मचेतसा निराशे निर्ममो भूत्वा बुद्धमसमिगतज्वर जिमे माता निदानित्यमनुतिष्ठन्ति मानवाः स्वभावं मुच्यन्ते तेति कर्मभिः जेते ताराभ्यनुयन्तो नानुतिष्ठन्ति मे मातं सर्वज्ञानाविभूरंस्तं विधिनस्तानते सदृशं ज्येष्ठं तनिष्वङ्गस्याः प्रकृते ज्ञानमानपि प्रकृते जन्निर्भूतानि निग्रहं किं करिष्यति इन्द्रियं स्यात् रागमते सौम्यं स्थितो तयोर्नामसमागच्छेत् ह्यस्यं परिपन्थिनो श्रेयान् स्वधर्मविगुणः परं धर्मान् स्वनुष्ठितात् स्वधर्मे निधनात् श्रेयः परं धर्मं भयावहः अर्जुनवाच नथ केन प्रयुक्तोऽयं पापं सरति पुरुष अनिच्छनपि वा श्रेयं बलादेव नियोजित श्री भगवानुवाच कामयेषं क्रोधयेषं रजोगुणसमुद्भव महासन्नो महापाप विद्यो नामेह वैरिणम् धूमेनाव्रियते बन्धि जटादशो बलेन च यतो वेना
अमृता ज्ञानमेतेन ज्ञानिनो नित्यपरिणाम कामरूपेण कौन्तेयं न सूरेण नलिन च इन्द्रियाणि मनोबुद्धिरसाधिष्ठानमुच्यते एतैर्विरोधयेते सा ज्ञानमावृत्य देहिनम् तस्मात् नियम्य भारतसभा पाप्मानवजहि ज्ञानविज्ञानरसनम् इन्द्रियाणि परायाम् इन्द्रियेभ्यो परमनः मनसस्तु परार्मोति यमोधे परतस्तु स देवर्भूते परमोद्ध्वा संस्तनभ्यात्मनव जन्मे सतो महाबाहु कामरूप दुरासदम् ॐ तत्सदित् श्रीमद्भगवद्गीतायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगे नाम तृतीयो पुष्पाञ्जलि श्रीकृष्णार्पणमस्तु।